ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ವಿಶೇಷವಾಗಿ ಈ ಶಾಲಾ ಮಕ್ಕಳಿಗೆ ನಿಧಾನವಾಗಿ ಹೇಳ್ಕೊಡ್ತೀನಿ ನೀವು ಅದನ್ನು ಅಭ್ಯಾಸ ಮಾಡಬಹುದು ಕಲ್ಯಾಣ ವೃಷ್ಟಿ ಕಲ್ಯಾಣ ವೃಷ್ಟಿಭಿ ವಾಮೃತ ಪೋರಿತಾ ಲಕ್ಷ್ಮೀ ಸ್ವಯಂ ವರಣ ಮಂಗಲ ದೀಪಿಕಾಭಿ सेवाभिरं तव पादसरोजमोले नाकारि किं मनसि भाग्यवतां जना एतावदेव जननी स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्यतरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुभयापृतस्य ईशत्वनाम कलुषाः कतिवा ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः एकः स एव जननि स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत्प्रणतिं करोति लब्ध्वा सकृत्त्रिपुरसुन्दरि तावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षम् कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणिर्भुवनत्रयेपि ह्रीं कारमेव तव नाम गृणन्ति वेग मातस्त्रिपोर्विनये त्रिपुरे त्रिनेत्रे त्वसंस्मृतौ यमभटाभिभवं विहाय दीव्यति नन्दनवने सः लोकपालैः हन्तुः पुरामधिगलं परिपीयमानः क्रूरः कथं न भविता गरलस्य वेगः नाश्वासनाय यदि मातरि देहस्य शश्वतमृताप्लुत सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवि त्वदङ्घ्रिसरसीरुहयोः प्रणामः किञ्च स्फुरन्मकुटमुज्ज्वलमातपत्रं द्वे चामरे च महतीं वसुधां ददाति प्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकयत्रिपुरसुन्दरि मामनाथं त्वयेव भक्तिभरितं त्वयि बद्धतृष्णम् हन्तेतरेष्वपि मनांसि निधाय चानी भक्तिं वहन्ति किल पामरदैव तेषु त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि त्वमेव लक्ष्येषु सस्वपि कटाक्षनिरीक्षणानाम् आलोकय त्रिपुरसुन्दरि मां कदाचित् नूनं मया तु सदृशः करुणैकपात्रम् जातो जनिष्यति जनो न च जायते वा ह्रीं ह्रीमिति प्रतिदिनं जपतां तवाख्यां किं नाम दुर्लभमिह त्रिपुराभिवांसे माला